गुरुर्ब्रह्मा गुरुर्विष्णुर्गुरुर्देवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्री गुरवे नमः। श्रियः कान्ताय कल्याण निधगे निधगेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्। श्रीनिवास परब्रह्मणे नमः। ओं नमो वेंकटेशाय। विप्रौह दर्शनात् सद्यः क्षीयन्ते पापराशिगः वंदनान् मंगलावाप्तिः अर्चनात् अच्युतं पदं। వేదస్వరూపమైనటువంటి శ్రీ వెంకటేశ్వరుని దివ్య చరణాలకు నమస్కారం చేస్తూ తిరుమల తిరుపతి దేవస్థానం వారు ప్రతి గ్రామంలోని ఒక్కొక్క వేద పండితుని నియమించి ఆ యొక్క దేవాలయాల్లో వేదపారాయణాన్ని చేయిస్తున్నారు. కానీ లోకోపకారంగా సమస్త ప్రాణులు కూడా ఆనందంగా ఉండాలని కోరుకుంటూ తిరుమల తిరుపతి దేవస్థానం వారు రంగనాయకుల మండపంలో ప్రతినిత్యము కూడా వైదిక బృందం పండితుల బృందం చేత వేదపారాయణాన్ని చేయిస్తూ ఎస్విబిసి ఛానల్ ద్వారా దాన్ని ప్రత్యక్ష ప్రసారం చేస్తున్నారు. అది అందరూ విని ఆయురారోగ్యాలతో ఐశ్వర్యాలతో ఉండాలని చెప్పి శ్రీ వెంకటేశ్వరుని అనుగ్రహం ప్రతి కుటుంబాలకి చేరాలి అని చెప్పి ఈ యొక్క దేవస్థానం తరపున అందరూ కోరుకుంటున్నారు. అలాగే వేద పండితులని దర్శనం చేయించేతే చాలా విశేషమైనటువంటి పుణ్యం వస్తుంది అని చెప్పబడుతోంది. ఆ వేద పండితులే ప్రత్యక్షమైనటువంటి వెంకటేశ్వర స్వామి స్వరూపము, ఈశ్వర స్వరూపముగా చెప్పబడుతున్నటువంటి ఈ యొక్క పండితుల బృందానికి అందరికీ కూడా నిరంతరము అందరూ దర్శనం చేయడం చేత శ్రీ వెంకటేశ్వర స్వామి వారిని దర్శనం చేస్తే ఏ రకమైనటువంటి పుణ్యం వస్తుందో వేదం వింటే అదే పుణ్యం వస్తుంది అని చెప్పబడుతోంది. కనుక ఈ వేదాన్ని ప్రత్యక్ష ప్రసారం చేస్తూ ప్రతి గృహంలోని ఆ యొక్క టీవీల్లో వీక్షణ చేయడం ద్వారా అందరికీ ఆయురారోగ్యాలు కలగాలని చెప్పి దేవస్థానం తరపున కోరుకుంటూ పండితులందరూ కూడా కృష్ణ యజుర్వేదం క్రమభాగాన్ని పారాయణ చేస్తున్నారు. ఇటుపైన పారాయణ ప్రారంభమవుతోంది. ఓం నమో వెంకటేశాయ. దేవహూతమాగుం అశ్వాన్ దేవహూతమానితి దేవహూతమాన్ అశ్వాగం అగ్నే అగ్నే రథీరివ ఇవేతివ నిహోతా హోతా పూర్వ్యః పూర్వ్యః సదః సద ఇతి సదః ఉతనః నో దేవా దేవదేవాన్ దేవాం అచ్చా अच्छा वोचः वोचो विदुष्टरः विदुष्टरमिति विदुः तरः श्रद्विश्वा विश्वा वाल्या वाल्या गृधी गृधीति गृधी अगुं यद् यद्यविष्ठा यविष्ठ्य सहसः सहसः सूनो सूनवाहुता आहुतेत्याहुता यज्ञियः यज्ञवेत्युता यज्ञयो भुवः भुव इति भुवः अयमग्निः अग्निः सहस्रिणः सहस्रिणो वाजस्य वाजस्य शतिनः शतिनस्पतिः पतिरिति पतिः मूर्धा कविः कविरयीणाम् रयीणामिति रयीणाम् तन्नेमिम् नेभे मृभवः मृभवो यथा यथा आनमस्व
नमस्वसहोतिभिः सहोतिभिरिति सहोतिभिः नेदीयो यज्ञं यज्ञमङ्गिरः अंगिर इत्यङ्गिरः तस्मै नूनमभिद्यवे अभिद्यवे वाचा अभिद्यव इत्यभिद्यवे वाचा विरूपा विरूपमित्यया विरूपेति विरूपा नित्ययेति नित्यया वृष्णे चोदस्व सुष्टुतिं सुष्टुतिमिति सुस्तुतिं श्विदस्य अस्य सेनयाग्नेः अग्नेरपाकचक्षसः अपाकचक्षस इत्यपाकचक्षसः पणिङ्गोषु गोषु स्तनामहे स्तनामः इति स्तनामहे मानः नो देवानां विषः विषः प्रस्नातिरिव प्रस्नातिरिति प्रस्नाति इवोस्राः उस्राः वृषन्ना नः आसुरग्नियाः अग्निया इत्यग्नियाः मानः न समस्य दूढ्यः परिद्वेषसः परिद्वेषसो अगुंहतिः परिद्वेषस इति परिद्वेषसः अगुंहतिरित्यगुंहतिः ऊर्मिर्ना नावमा आवधीत वधीरिति वधीत नमस्ते ते अस्मे अग्नओजसे ओजसे गृह्णन्ति देवकृष्टयः कृष्टय इति कृष्टयः अमैरमित्रम् अमित्रमर्दया अर्दयेत्यर्दया उमित्सु सुनः नो गविष्टये गविष्टये गविष्टय इति गो इष्टये अग्ने संवेशिषः संवेशिषो रयिं संवेशिष इति संवेशिषः रयिमिति रयिम् उरुरुदित्युरुकृतु उरुणः कृधीति कृधी मानः नो अस्मिन् महाधने परा महाधन इति महाधने परावृत् भारभृत् भारभृत्यथा भारभृदिति भारभृत् यथेति यथा संवर्गमिति संवर्गम् सर्वं रयिं जया जयेति जया अन्यमस्मत् अस्मद्धिया धिया इयमग्ने अग्ने शिशक्तु दुच्छुना दुच्छुनेति दुच्छुना वर्धानः नो अमवत्शवः शवदित्यमावत् शव इति शवः यस्याजुषत्
अजशन्मनस्मिनः नमस्विनश्मी शमी मधुर्मखस्य अधुर्मखस्य वा अधुर्मखस्येत्यदुः मखस्य वेदि वा तङ्घा वेद इदग्निः अग्निर्वृथा वृथावधि अधित्यवधि परस्य अधि अधिसंवतः संवतो वरान् संवत इति संवतः अपरामु अभि अभ्या आतरा तरेति तरा यत्राहम् अहमस्मि अस्मितान् तागुम् अव अवेत्यव विद्माहि हिते ते पुरा पुरा वयम् वयमग्ने अग्ने पितुः पितुर्यथा यथा वसः अवस इत्यवसः ते सुम्नम् सुम्नमीमहे ईमह इतीमहे यमुग्रः उग्र इव शर्यः शर्यः तिग्मशृङ्गः तिग्मशृङ्गो तिग्मशृङ्ग इति तिग्मशृङ्गः नवपुंसकः वपुंसक इति वपुंसकः अग्ने पुरः पुरो रुरोचथा रुरोचिथेति रुरोचिथा सखाय संवह वः संयञ्चम् संयञ्चमिषम् इषद्वस्तोमम् स्तोमम् चाग्नये अग्नय इत्यग्नये परशिष्ठाय क्षितीनाम् क्षितीनामूर्जः ऊर्जो नप्रे सहस्वते सहस्वत इति सहस्वते सगो समिति सं इष्युवसे युवसे वृषन्नो वृषन्नग्ने अग्ने विश्वानि विश्वान्यर्यः अर्या एत्या एडस्पदे पदे समिध्यसे इत्यसयसः सनः नो वसूनि वसून्या आभरा भरेति भरा प्रजापते सह प्रजापत इति प्रजापते सवेदा वेद सोमाभूषण सोमाभूषणमौ सोमाभूषणेति सोमाभूषणा इमौ देवौ देवामिति देवौ उषन्तस्त्वा हवामहे हवामः उषन्तः उषन्तः समिधीमहि धीमहि धीमहि उषन्नुषतः उषत आवह वह पितॄन् हविषे अत्तवे अत्तव इत्यत्तवे वगुं सोम प्रचिकितः प्रचिकितो मनीषा प्रचिकित इति प्रचिकितः मनीषा त्वमो रजिष्ठमनु अनुनेषि नेषि पन्था
बन्धामिति बन्धां तव प्रणीति प्रणीतितरः प्रणीति प्राणीति पितरो नः न इन्दो इन्दो देवेषु इन्दो इति इन्दो देवेषु रत्नम् रत्नमभजन्त अभजन्त धीराः धीरा इति धीराः त्वया हि नः नः सोम पितरः सोम सोमपूर्वे पूर्वे कर्माणि कर्माणि चक्रुः चक्रुः पवमान पवमान धीराः धीरा इति धीराः वन्वन्नपातः नपातः परिधीर् परिधीगोरपः परिधीनिति परिधीन् अपोर्नो ऊर्नु वीरेभिः वीरेभिरश्वैः अश्वैर्मघवा मघवा भव मघवेति मघवा भवानः न इति नः त्वपुं सोम सोमपितृभिः पितृभिः संविधानः पितृभिरिति पितृभिः संविधानो नो संविधान इति संविधानः अनुद्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवी द्यावा पृथिवी आततन्था ततन्थेति ततन्था तस्मै ते तरिन्दो इन्दो हविषा इन्दो इति इन्दो हविषा विधेम विधेम वयं वयग्स्याम स्याम पतयः पतयो रयीणाम् रयीणामिति रयीणाम् अग्निष्वात्ताः पितरः अग्निष्वात्ता इत्यग्निष्वात्ताः पितरः ये इह गच्छत गच्छत सदः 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 सद इति सदः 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 सुप्रणीतयः सुप्रणीतय इति सुप्रणीतयः अत्ता हवीगुंषि हवीगुंषि प्रयतानि प्रयतानि बर्हिषि प्रयतानि दिप्रायतानि बर्हिष्यथा अथा रयिं सर्ववीरं सर्ववीरं दधातन सर्ववीरमिति सर्ववीरं दधातनेति दधातन बर्हिषद पितरः बर्हिषद इति बर्हिषदः पितर ऊती ऊत्यर्वाक अर्वा इमा इमावः ओ हव्या हव्या चक्रुमा चक्रुमा जुषध्वं जुषध्वमिति जुषध्वम् आगता गतावसा अवसा शन्तमेन शन्तमेनाथा शन्तमेनेति शन्तमेन अथास्मभ्यम् अस्मभ्यकोशम् अस्मभ्यमित्यस्माभ्यम् शय्योः योररवः हरपो दधाता दधातेति दधाता अहम्
अवित्सि सुविदत्रानिति सुविदत्रान अवित्सि न पातम् न पातम् च विक्रमणम् विक्रमणम् च विक्रमणमिति विक्रमणम् च विष्णोः विष्णोरिति विष्णोः बर्हिषदो ये बर्हिषद इति बर्हिषदः ये स्वधया स्वधया सुतस्य स्वधयेति स्वाधया सुतस्य भजन्तः भजन्त पितरः पितृस्ते तरिह इहागमिष्ठाः आगमिष्ठा इत्यागमिष्ठाः आगता गता अवसा शन्तमेना शन्तमेनाथ शन्तमेनेति शन्तमेना अथास्मभ्यम् अस्मभ्यमुषम् अस्मभ्यमित्यस्माभ्यम् शय्योः यो रथः रथो दधातः दधातमेति दधातः अहम् पितॄन् सुविदत्रान् सुविदत्रागुम् अवित्सि सुविदत्रानिति सुविदत्रान् अवित्सि न पातम् च विक्रमणम् विक्रमणम् च विक्रमणमिति विक्रमणम् च विष्णोः विष्णोरिति विष्णोः बर्हिषदो ये बर्हिषद इति बर्हिषदः ये स्वधया स्वधया सुतस्य स्वधयेति स्वाधया सुतस्य भजन्त भजन्त पित्वः पितृस्ते तरिह इहागमिष्ठाः आगमिष्ठा इत्यागमिष्ठाः उपहूताः पितरः उपहूता इत्युपहूताः पितरः सोम्यासः सोम्यासो बर्हिष्येषु बर्हिष्येषु निधिषु निधिषु प्रियेषु प्रियेष्विति निधिषु प्रियेष्विति प्रियेषु तः आगमन्तु गमन्तु ते तैह इह श्रुवन्तु श्रुवन्त्वति अधिब्रवन्तु ब्रुवन्तु ते अभवन्तु अवन्वस्मान् अस्मानित्यस्मान् उदीरता ईरधामवरे अवरमुद उत्परासः परासमुद उन्मध्यमाः मध्यमाः पितरः पितरः सोम्यासः सोम्यास इति सोम्यासः असुये य ईयुः ईयुरमृगाः अमृगार्थज्ञाः अर्थज्ञास्ते रथज्ञा इत्युतज्ञाः तेनः नोवन्तु अवन्तु पितरः पितरो हवेषु हवेष्विति हवेषु इदं पितृभ्यः पितृभ्यो नमः पितृभ्य इति पितृभ्यः नमो अस्तु अस्त्वद्य अद्य ये पूर्वासः पूर्वासो ये य उपरासः उपरास ईयुः ईयुः ये पार्थिवे पार्थिवे रजसि रजस्या आनिषत्ताः निषत्ताये निषत्ता इति निषत्ताः ये वा नो
सुरजनासु सुरजनासु भिक्षु सुरजनास्विति सुरजनासु भिक्ष्विति भिक्षु अथा यथा यथा नः पितरः पितरः परासः परासः प्रत्नासः प्रत्नासो अग्ने अग्नरतमं रतमाशुषाणाः शुषाणाः शुचीदयन् दीधितिं दीधितिमुक्थशासः मुक्थशासः क्षामा मुक्थशास इत्युक्तः शासः क्षामा भिन्दन्तः भिन्दन्तो अरुणीः अरुणीरप अपव्रन्न व्रन्निर्व्रन्न यदग्ने अग्ने कव्यवाहन कव्यवाहन पितॄन् कव्यवाहनेति कव्यवाहन पितॄन् यक्षि यक्षिर्वृधः रथावृध इत्युर्वृधः हव्यानि हव्यानि वक्ष्यसि वक्ष्यसि देवेभ्यः देवेभ्यश्च च पितृभ्यः पितृभ्यः पितृभ्य इति पितृभ्यः एत्या ममग्ने अग्न ईडितः ईडितो जातवेदः जातवेदो वाद जातवेद इति जातवेदः अवाढव्यानि हव्यानि सुरभीणि सुरभीणि कृत्वा कृत्वेति कृत्वा प्राणाः अदा पितृभ्यः पितृभ्यः स्वधया पितृभ्य इति पितृभ्यः स्वधया ते स्वधयेति स्वाधया ते अक्षन् अक्षन्नद्धि अद्धि त्वं देव देव प्रयता प्रयता हवीगुंषि प्रयतेति प्रायता हवीगुंषीति हवीगुंषि मातरी कव्यैः कव्यैर्यमः यमो अङ्गिरोभिः अङ्गिरोभिर्बृहस्पतिः बृहस्पतिरित्यङ्गिरः बृहस्पतिर्ऋक्वभिः ऋक्वभिर्वावृधानः ऋक्वभिरित्यर्क्वाभिः वावृधान इति वावृधानः यायुश्च च देवाः देवा वावृधुः वावृधुर्ये ये च देवान् देवान् स्वधया स्वधयान्ये स्वधयेति स्वाधया अन्ये वदन्ति मदन्तीति मदन्ति इमै यम प्रस्तरम् प्रस्तरमा प्रस्तरमिति प्रास्तरम् आहि सीराङ्गिरोभिः अङ्गिरोभिर्पितृभिः अङ्गिरोभिरित्यङ्गिरः पितृभिः संविधानः पितृभिरिति पितृभिः संविधान इति संविधानः आत्वा त्वा मन्त्राः मन्त्राः कविशस्ताः कविशस्ता वहन्तु कविशस्ता इति कविशस्ताः वहन्तेना एनारायन् राजन् हविषा हविषा मादयस्व मादयस्वेति मादयस्व अङ्गिरोभिरा अङ्गिरोभिरित्यङ्गिरः आगहि गहि यज्ञेभिः
यमवैरूपैः वैरूपैरिह इह मादयस्व मादयस्वेति मादयस्व विवस्वन्तगुहुवे यः यः पिता पिता तेऽस्मिन् अस्मिन् यज्ञे यज्ञे बर्हिषि बर्हिष्या निषद्य निषद्येति निषद्य अंगिरसो नः पितरः पितरो न भग्वाः न भग्वाः अथर्वाणः अथर्वाणो भृगवः भृगवः सोम्यासः सोम्यास इति सोम्यासः तेषां वयगो सुमतौ सुमतौ यज्ञियानां सुमताविति सुमतौ यज्ञियानामपि अपि भद्रे भद्रे सौमनसे सौमनसे श्यामा श्यामेति श्यामा प्रजापतिरकामयत प्रजापतिरिति प्रजापतिः अकामयत प्रजाः प्रजासृजेय प्रजा इति प्राजाः सृजेयेति इति सः सतपः तपोतप्यत अतप्यत सः सर्पान् सर्पान् सृजत असृजत सः सोकामयत अकामयत प्रजाः प्रजासृजेय प्रजा इति प्राजाः सृजेयेति इति सः द्वितीयम् द्वितीयमतप्यत अतप्यत सः स वयागुंसि वयागुस्य सृजत असृजत सः सोकामयत अकामयत प्रजाः प्रजासृजेय प्रजा इति प्राजाः सृजेयेति इति सः तृतीयम् तृतीयमतप्यत अतप्यत सः स एतम् दीक्षितवादम् दीक्षितवादमपश्यत् दीक्षितवादमिति दीक्षितवादम् अपश्यत्तम् तमवदत् अवदत्ततः ततो वै सः स प्रजाः प्रजाः सृजत प्रजा इति प्राजाः असृजत यत्तपः तपस्तप्त्वा तप्त्वा दीक्षितवादम् दीक्षितवादम् वदति दीक्षितवादमिति दीक्षितवादम् वदति प्रजाः प्रजा एव प्रजा इति प्राजाः एव तद्यजमानः यजमानः सृजते सृजते यद्वै दीक्षितः दीक्षितो मेध्यम् मेध्यम् पश्यति अपास्मात् अस्मात् दीक्षा ग्रामति नीलमस्य अस्य हरः हरो येद्यबद्धम् अबद्धम् मनः मनो दरिद्रम् चक्षुः
चक्षुः सूर्यः सूर्यो ज्योतिषाः श्रेष्ठः श्रेष्ठो दीक्षे माहासीः आसीरिति इत्याह नास्यात् अस्मात् दीक्षा अपक्रामति क्रामति नास्य अस्य नीलं न हरः हरो येति येत्यबद्धं दीक्षितमभिवर्षति दिव्याः अभिवर्षतीत्यभिवर्षति दिव्याः आपोषान्ताः अशान्ताओजः ओजो बलं दीक्षान्तपः तपोस्य अस्य निर्घ्नन्ति उन्दतीर्बलं बलं धत्तौजः ओजो बलं धत्तमा मे दीक्षा मा तपः तपोनिः निर्मधिष्ठ अधिष्ठेति इत्याह एव सर्वं सर्वमात्मन् आत्मन् धत्ते नास्य अस्योजः ओजो बलं न दीक्षा तपोस्य अस्य निर्घ्नन्ति उन्दतीर्बलं बलं धत्तौजः ओजो धत्तमा मे दीक्षास्य अस्य देवता सह अस्मादेतर्हि तिर इव यर्हि याति तमीश्वरं रक्षागुंसि भद्रादहि ॐ श्रियः कान्दाय कल्याण निधयेर्धिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम्।